श्री गणेशाय नमः। अथ श्री शिव अष्टोत्तर शतनाम स्तोत्र विनियोगः। ओम अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः श्री शाम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथ। ओम शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः श्रुतिकण्ठः शिवाप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिरबुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। अथ श्री गौरीपति शतनाम स्तोत्र। नमो रुद्राय नीलाय भीमाय परमात्मने कपर्दिने सुरेशाय व्योमकेशाय वै नमः वृषभध्वजाय सोमाय सोमनाथाय शम्भवे दिगम्बराय भर्गाय उमाकान्ताय वै नमः तपोमयाय भव्याय शिवश्रेष्ठाय विष्णवे व्यालप्रियाय व्यालाय व्यालानां पतये नमः महीधराय व्याघ्राय पशूनां पतये नमः पुरान्तकाय सिंहाय शार्दूलाय मखाय च मीनाय मीननाथाय सिद्धाय परमेष्ठिने कामान्तकाय बुद्धाय बुद्धीनां पतये नमः कपोताय विशिष्टाय शिष्टाय सकलात्मने वेदाय वेदजीवाय वेदगुह्याय वै नमः दीर्घाय दीर्घरूपाय दीर्घार्थाय विनाशिने नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः गजासुरमहाकाल अन्धकासुरभेदिने नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञात्रे ज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेवहराय च त्रिनेत्राय त्रिवेदाय वेदांगाय नमो नमः अर्थाय चार्थरूपाय परमार्थाय वै नमः
विश्वभूपाय विश्वाय विश्वनाथाय वै नमः। शंकराय च कालाय कालावयवरूपिणे अरूपाय विरूपाय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने भूयो नमस्ते कृत्तिवाससे शशाङ्कशेखरायेश अयोग्रभूमिशयाय च दुर्गाय दुर्गपाराय दुर्गावयवसाक्षिणे लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रलयरूपाय प्रणवार्थाय वै नमः। मृत्युञ्जयायात्मभवस्वरूपिणे गौरीपते सकलमङ्गलहेतवे नमः। अथ श्री महामृत्युंजय स्तोत्र। ओम अस्य श्री महामृत्युंजय स्तोत्र मंत्रस्य श्री मार्कंडेय ऋषिः अनुष्टुप छन्दः। श्री मृत्युंजयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षशत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररुगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव
त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय शाम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महाकाल कवचम्। ॐ ह्रः शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शव्येन शौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेऽव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति स शास्त्रज्ञानमाप्नोति सोचिरायुन्मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखिद्वर्म स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिं धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। अथ श्री दारिद्र्यदहन शिव स्तोत्रम्। विश्वेश्वराय नरकारणवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय
नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री शिव अष्टोत्तर शतनाम स्तोत्र विनियोगः। ओम अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री शाम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। ओम शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः श्रुतिकण्ठः शिवाप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिरबुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। अथ श्री गौरीपति शतनाम स्तोत्र। नमो रुद्राय नीलाय भीमाय परमात्मने कपर्दिने सुरेशाय व्योमकेशाय वै नमः वृषभध्वजाय सोमाय सोमनाथाय शम्भवे दिगंबराय भर्गाय उमाकान्ताय वै नमः तपोमयाय भव्याय शिवश्रेष्ठाय विष्णवे व्यालप्रियाय व्यालाय व्यालानां पतये नमः महीधराय व्याघ्राय पशूनां पतये नमः पुरान्तकाय सिंहाय शार्दूलाय मखाय च मीनाय मीननाथाय
सिद्धाय परमेष्ठिने कामान्तकाय बुद्धाय बुद्धीनां पतये नमः कपोताय विशिष्टाय शिष्टाय सकलात्मने वेदाय वेदजीवाय वेदगुह्याय वै नमः दीर्घाय दीर्घरूपाय दीर्घार्थाय विनाशिने नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः गजासुरमहाकाल अन्धकासुरभेदिने नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञात्रे ज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेवहराय च त्रिनेत्राय त्रिवेदाय वेदांगाय नमो नमः अर्थाय चार्थरूपाय परमार्थाय वै नमः विश्वभूपाय विश्वाय विश्वनाथाय वै नमः शंकराय च कालाय कालावयवरूपिणे अरूपाय विरूपाय सूक्ष्मसूक्ष्माय वै नमः श्मशानवासिने भूयो नमस्ते कृत्तिवाससे शशाङ्कशेखरायेश अयोग्रभूमिशयाय च दुर्गाय दुर्गपाराय दुर्गावयवसाक्षिणे लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः नमः प्रलयरूपाय प्रणवार्थाय वै नमः मृत्युञ्जयायात्मभवस्वरूपिणे गौरीपते सकलमङ्गलहेतवे नमः। अथ श्री महामृत्युञ्जय स्तोत्र। ओम अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षशस्त्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररुगताम् नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारो कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय शाम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महाकाल कवचम्। ॐ ह्रः शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शव्येन शौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेऽव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति स शास्त्रज्ञानमाप्नोति सोचिरायुन्मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखिद्वर्म स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिं धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। अथ श्री दारिद्र्यदहन शिव स्तोत्रम्। विश्वेश्वराय नरकारणवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय
भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री शिव अष्टोत्तर शतनाम स्तोत्र विनियोगः। ओम अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री शाम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। ओम शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः श्रुतिकण्ठः शिवाप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिरबुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकशुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः
भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। अथ श्री गौरीपति शतनाम स्तोत्रम्। नमो रुद्राय नीलाय भीमाय परमात्मने कपर्दिने सुरेशाय व्योमकेशाय वै नमः। वृषभध्वजाय सोमाय सोमनाथाय शम्भवे दिगम्बराय भर्गाय उमाकान्ताय वै नमः। तपोमयाय भव्याय शिवश्रेष्ठाय विष्णवे व्यालप्रियाय व्यालाय व्यालानां पतये नमः। महीधराय व्याघ्राय पशूनां पतये नमः। पुरान्तकाय सिंहाय शार्दूलाय मखाय च मीनाय मीननाथाय सिद्धाय परमेष्ठिने कामान्तकाय बुद्धाय बुद्धीनां पतये नमः। कपोताय विशिष्टाय शिष्टाय सकलात्मने वेदाय वेदजीवाय वेदगुह्याय वै नमः। दीर्घाय दीर्घरूपाय दीर्घार्थाय विनाशिने नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः। गजासुरमहाकाल अन्धकासुरभेदिने नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञात्रे ज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेवहराय च त्रिनेत्राय त्रिवेदाय वेदांगाय नमो नमः। अर्थाय चार्थरूपाय परमार्थाय वै नमः। विश्वभूपाय विश्वाय विश्वनाथाय वै नमः। शंकराय च कालाय कालावयवरूपिणे अरूपाय विरूपाय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने भूयो नमस्ते कृत्तिवाससे शशाङ्कशेखरायेश अयोग्रभूमिशयाय च दुर्गाय दुर्गपाराय दुर्गावयवसाक्षिणे लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रलयरूपाय प्रणवार्थाय वै नमः। मृत्युञ्जयायात्मभवस्वरूपिणे गौरीपते सकलमङ्गलहेतवे नमः। अथ श्री महामृत्युञ्जय स्तोत्रम्। ओम अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षशस्त्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररुगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारो कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय शाम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महाकाल कवचम्। ओं ह्रः शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शव्येन शौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति स शास्त्रज्ञानमाप्नोति सोचिरायुन्मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखिद्वर्म स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिं धनकामो लभेद् वित्तं
पुत्रकामोऽलभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकारणवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री शिव अष्टोत्तर शतनाम स्तोत्र। विनियोगः। ओम अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री शाम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। ॐ शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः श्रुतिकण्ठः शिवाप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः
पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिरबुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। अथ श्री गौरीपति शतनाम स्तोत्र। नमो रुद्राय नीलाय भीमाय परमात्मने कपर्दिने सुरेशाय व्योमकेशाय वै नमः। वृषभध्वजाय सोमाय सोमनाथाय शम्भवे दिगम्बराय भर्गाय उमाकान्ताय वै नमः। तपोमयाय भव्याय शिवश्रेष्ठाय विष्णवे व्यालप्रियाय व्यालाय व्यालानां पतये नमः। महीधराय व्याघ्राय पशूनां पतये नमः। पुरान्तकाय सिंहाय शार्दूलाय मखाय च मीनाय मीननाथाय सिद्धाय परमेष्ठिने कामान्तकाय बुद्धाय बुद्धीनां पतये नमः। कपोताय विशिष्टाय शिष्टाय सकलात्मने वेदाय वेदजीवाय वेदगुह्याय वै नमः। दीर्घाय दीर्घरूपाय दीर्घार्थाय विनाशिने नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः। गजासुरमहाकाल अन्धकासुरभेदिने नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञात्रे ज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेवहराय च त्रिनेत्राय त्रिवेदाय वेदांगाय नमो नमः। अर्थाय चार्थरूपाय परमार्थाय वै नमः। विश्वभूपाय विश्वाय विश्वनाथाय वै नमः। शंकराय च कालाय कालावयवरूपिणे अरूपाय विरूपाय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने भूयो नमस्ते कृत्तिवाससे शशाङ्कशेखरायेश अयोग्रभूमिशयाय च दुर्गाय दुर्गपाराय दुर्गावयवसाक्षिणे लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रलयरूपाय प्रणवार्थाय वै नमः। मृत्युञ्जयायात्मभवस्वरूपिणे गौरीपते सकलमङ्गलहेतवे नमः। अथ श्री महामृत्युञ्जय स्तोत्र। ओम अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षशस्त्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररुगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारो कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय शाम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महाकाल कवचम्। ॐ ह्रः शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शव्येन शौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति स शास्त्रज्ञानमाप्नोति सोचिरायुन्मृत्युमाप्नुयात्
मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखिद्वर्म स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिं धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकारणवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री शिव अष्टोत्तर शतनाम स्तोत्र। विनियोगः। ओम अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री शाम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। ओम शिवो महेश्वरः शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः
कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिरबुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकशुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। अथ श्री गौरीपति शतनाम स्तोत्र। नमो रुद्राय नीलाय भीमाय परमात्मने कपर्दिने सुरेशाय व्योमकेशाय वै नमः। वृषभध्वजाय सोमाय सोमनाथाय शम्भवे दिगम्बराय भर्गाय उमाकान्ताय वै नमः। तपोमयाय भव्याय शिवश्रेष्ठाय विष्णवे व्यालप्रियाय व्यालाय व्यालानां पतये नमः। महीधराय व्याघ्राय पशूनां पतये नमः। पुरान्तकाय सिंहाय शार्दूलाय मखाय च मीनाय मीननाथाय सिद्धाय परमेष्ठिने कामान्तकाय बुद्धाय बुद्धीनां पतये नमः। कपोताय विशिष्टाय शिष्टाय सकलात्मने वेदाय वेदजीवाय वेदगुह्याय वै नमः। दीर्घाय दीर्घरूपाय दीर्घार्थाय विनाशिने नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः। गजासुरमहाकाल अन्धकासुरभेदिने नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञात्रे ज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेवहराय च त्रिनेत्राय त्रिवेदाय वेदांगाय नमो नमः। अर्थाय चार्थरूपाय परमार्थाय वै नमः। विश्वभूपाय विश्वाय विश्वनाथाय वै नमः। शङ्कराय च कालाय कालावयवरूपिणे अरूपाय विरूपाय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने भूयो नमस्ते कृत्तिवाससे शशाङ्कशेखरायेश अयोग्रभूमिशयाय च दुर्गाय दुर्गपाराय दुर्गावयवसाक्षिणे लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रलयरूपाय प्रणवार्थाय वै नमः। मृत्युञ्जयायात्मभवस्वरूपिणे गौरीपते सकलमङ्गलहेतवे नमः। अथ श्री महामृत्युञ्जय स्तोत्र। ओम अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्युशान्त्यर्थं
सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षशस्त्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररुगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारो कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय शाम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महाकाल कवचम्। ॐ ह्रः शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शव्येन शौ मम। ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद् गुह्यदेशके। कूर्चयुग्मं पातु पादौ
स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेऽव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति स शास्त्रज्ञानमाप्नोति सोचिरायुन्मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखिद्वर्म स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिं धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकारणवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु।